श्रीमद् वाल्मीकि रामायणं युद्धकाण्डम् अष्टषष्टितमः सर्गः। कुम्भकर्णं हतं दृष्ट्वा राघवेन महात्मना राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन् राजन् सकालसङ्काश संयुक्तकालकर्मणा विद्राव्य वानरीं सेनां भक्षयित्वा च वानरान् प्रतपित्वा मुहूर्तं तु प्रशान्तो राम तेजसा कार्येणार्धं प्रविष्टेन समुद्रं भीमदर्शनं निकृत्त नासकारे नासाकर्णेन विक्षरद्रुधिरेण च रुद्धां द्वारं शरीरेण लङ्काया पर्वतोपमः कुम्भकर्णस्तव भ्राता काकुत्स्थशरपीडितः अगण्डभूमौ विवृतो दावदग्ध इव द्रुमः श्रुत्वा विनिहतं संख्ये कुम्भकर्णं महाबलं रावण शोक संतप्तो मुमोह च पपात च पितृव्यं निहतं श्रुत्वा देवान्तकरणा कनरान्तको त्रिशिराश्चातिकायश्च रुरुदुः शोकपीडिताः भ्रातरं निहतं श्रुत्वा रामेण क्लिष्टकर्मणा गहोदर महापार्श्वो शोकाकान्तो बभूवतुः ततः कृच्छ्रात् समासाद्य संज्ञां राक्षसपुङ्गवः कुम्भकर्णवधाधीनो विललापकुलेन्द्रियः हावीर रिपुदर्भग्न कुम्भकर्ण महाबल त्वं मां विहाय वै देवात् यातोऽसि यमसाधनम् मम शल्यं मनुद्रुत्य बान्धवानां महाबल शत्रुसैन्यं प्रताप्यैकः क्व मां संत्यज्य गच्छसि इदानीं स्वलवहं कल्वहं नास्मि यस्य मे पतितो भुजः दक्षिणोऽयं समाश्रित्य न बिभेमि सुरासुरान् कथमेवं विदो वीरो देवदानवदर्पः कालाग्निप्रतिमोह्यद्य राघवेन रणे हतः यस्य ते वज्रनिष्पेषो न कुर्याद्वयसव्यसनं सदा स कथं रामबाणार्थः प्रसुप्तोऽसि महीतले एते देवगणाः सार्धं मृषिभिर्गगने स्थिताः निहतं त्वां रणे दृष्ट्वा निनदन्ति प्रहर्षिताः ध्रुवमध्यैव संहृष्टा लब्धलक्षा प्लवङ्गमाः आरोक्षयन्तीह दुर्गाणि लङ्काद्वाराणि सर्वशः राज्येन नास्ति मे कार्यं किं करिष्यामि सीतया कुम्भकर्णविहीनस्य जीविते नास्ति मे मतिः यद्यहं भ्रातृहन्तारं न हन्मि युधि राघवम् ननु मे मरणं श्रेयो न चेदं व्यर्थजीवितम् अद्यैव तं गमिष्यामि देशं यत्रानुजो मम न हि भ्रातॄन् समुत्सृज्य क्षणं जीवितुमुत्सहे देवा हि मां हसिष्यन्ति दृष्ट्वा पूर्वापकारिणं कथमिन्द्रं जयिष्यामि कुम्भकर्णः ते त्वयि तदिदं मामनुप्राप्तं विभीषणवच शुभं यदज्ञानं यदज्ञानान्मया तस्य न गृहीतं महात्मनः विभीषण वचस्तावत् कुम्भकर्ण प्रहस्तयोः विनाशोऽयं समुत्पन्नो मां व्रीडयति दारुणः तस्यायं कर्मण प्राप्तो विपाको मम शोकदः यन्मया धार्मिकं श्रीमान् सवि निरस्तो विभीषणः इति बहुविधमाकुलान् माकुलान्तरात्मा कृपणमतीव इति प्रभु
बहुविधमाकुलान्तरात्मा कृपणमतीव विलप्य कुम्भकर्णम् न्यपतद्यपि दशाननो वृषात् तस्तम् अनुजामिन्द्र रिपुं हतम् विदित्वा। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे अष्टषष्टितमः सर्गः।